ईपीजी पाठशालायां भवतां भवतीनां च स्वागतम्। मम नाम रामराज उपाध्यायः, श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य पौरोहित्य विभागे उपाचार्योऽस्मि। अथर्ववेदीयोपनिषदः इति विषयम् अवलम्ब्य अहमत्र समुपस्थितोऽस्मि। अत्र उपनिषदां परिचयः, प्रश्नमुण्डकमाण्डुक्योपनिषदां वैशिष्ट्यं किमस्ति इति सर्वं विवेचितं भविष्यति। आदौ प्रस्तावना प्रस्तूयते। उपनिषद शब्दस्यार्थः सामान्यरूपेण रहस्यं भवति। आध्यात्मविद्या रहस्य प्रतिपादकानां वेदविभागानां उपनिषद संज्ञा भवति। सर्वोपनिषदां मध्ये सारं अष्टोत्तरं शतम् इति मुक्तिकोपनिषदा ज्ञायते। सर्वासु उपनिषत्सु अष्टोत्तरशतम् उपनिषदः सारयुक्तम् उपनिषदस्सन्ति। उक्तासु उपनिषत्सु अष्टोत्तरशतम् उपनिषदः मुख्यास्सन्ति। प्राप्यते यत् ऋग्वेदस्य दश उपनिषदः शुक्लयजुर्वेदस्य एकोनविंशति उपनिषदः कृष्णयजुर्वेदस्य द्वात्रिंशत् उपनिषदः सामवेदस्य षोडशोपनिषदः अथर्ववेदस्य च एकत्रिंशत् उपनिषदस्सन्ति। यथा अत्र संख्या दीयते, ऋग्वेदः दश, शुक्लयजुर्वेदः एकोनविंशतिः, कृष्णयजुर्वेदः द्वात्रिंशत्, सामवेदः षोडशः, अथर्ववेदः एकत्रिंशत्। ईशाम सर्वेषां योजने अष्टोत्तरशतम् उपनिषदः भवन्ति। मुण्डकोपनिषदि प्राप्यते। ईशकेन कठप्रश्न मुण्डमाण्डुक्यतित्तिरी ऐतरेयं च छान्दोग्यं बृहदारण्यकं दश। वर्तमाने तिस्रः उपनिषदः अथर्ववेदस्य प्राप्यन्ते। यासां नामानि प्रश्नमुण्डकमाण्डुक्योपनिषदस्सन्ति। आसां तिसॄणाम् एव अथर्ववेदीयोपनिषदः। उपनिषदां सामान्यपरिचयः। उपनिषदां ज्ञानाय चतुर्धा विभाज्यन्ते। प्राचीनगद्योपनिषदः, प्राचीनपद्योपनिषदः, उत्तरकालिकगद्योपनिषदः, आथर्वणोपनिषदश्च। आसां विवेचनम् इत्थं प्राप्यते। प्राचीनगद्योपनिषदः, अत्र ब्राह्मणग्रन्थानां कतिपयानां गद्यात्मकांशानां सङ्ग्रहोऽस्ति। यथा बृहदारण्यकोपनिषद्, छान्दोग्योपनिषद्, तैत्तिरीयोपनिषद्, ऐतरेयोपनिषद्, कौशीतकी उपनिषद्, केनोपनिषच्च। प्राचीनपद्योपनिषदः, अत्र कतिपयानां गद्यात्मकांशानां सङ्ग्रहो विद्यते। यथा कठोपनिषद्, ईशोपनिषद्, श्वेताश्वतरोपनिषद्, महानारायणोपनिषच्च। उत्तरकालिकगद्योपनिषदः, प्रसनोपनिषद्, मैत्रायणीयोपनिषद्, माण्डुक्योपनिषच्चेति। आथर्वणोपनिषदः, सामान्योपनिषद्, योगोपनिषद्, सांख्यवेदान्तोपनिषद्, शैवोपनिषद्, वैष्णवोपनिषद्, शाक्तोपनिषच्च। सर्वासाम् उपनिषदां मूलम् उद्देश्यम् अस्ति ब्रह्मज्ञानपूर्वकं परं पुरुषार्थस्य प्राप्तिः। पुरुषार्थचतुष्टये धर्मार्थकाममोक्षश्च स्वीक्रियन्ते। प्रश्नोपनिषदि
तृतीय प्रश्न पर्यन्तम् वर्ण विषयः अथर्ववेदीय पिप्पलाद साखीय ब्राह्मण भागस्यान्तरे प्रश्नोपनिषद आगच्छति। अत्र सुकेशा इत्यादयः षट् ऋषयः सन्ति। एतेषां सर्वेषां ऋषीणां प्रश्नानां उत्तराणि क्रमशः एकैकस्मिन् प्रश्ने विद्यते। अत्र त्रयाणां ऋषीणाम् उपरि अर्थात् त्रिषु प्रश्नेषु वर्णविषयाणां विवेचनम् इत्थम् अस्ति। भद्रं कर्णेभिरितिः वैदिकेन मन्त्रेण प्रारम्भो भवति। अनन्तरं प्रथमं प्रश्नम् आरभ्यते। ॐ सुकेशाच भारद्वाजः शैव्यश्च सत्यकामः सौर्यायणी च गार्ग्यः कौशल्यश्चाश्वलायनो भार्गवो वैदर्भिः कबन्धी कात्यायनस्ते हैते ब्रह्मपुरा ब्रह्मनिष्ठाः परं ब्रह्मान्वेषमाणा एष ह वै तत्सर्वं वक्ष्यतीति ते ह समित्पाणयो भगवन्तं पिप्पलादम् उपसन्नाः। अत्र उच्यते भरद्वाजस्य पुत्रः सुकेशा, शैव्यस्य पुत्रः सत्यकामः, गर्गगोत्रीयः सौर्यायणी, कौशलदेशीयः आश्वलायनः, विदर्भदेशीयः भार्गवः, कत्यस्य प्रपौत्रः कबन्धी चैते षट् ऋषयः ब्रह्मजिज्ञासया महर्षिपिप्पलादं प्रत्यगच्छन्। तेषाम् अभिप्रायः विज्ञाय ऋषिणा उक्तं भवन्तः तपस्विनः सन्ति, तथापि ममाश्रमे वर्षैकपर्यन्तं ब्रह्मचर्यस्य पालनपूर्वकं तपश्चर्यां कुर्वन्तु, तदनन्तरं स्वेच्छया प्रश्नाः पृच्छन्तु, यथा ज्ञानम् अहम् उत्तराणि प्रदास्यामि। उक्तेन प्रकारेण सर्वे ऋषयः वर्षैकपर्यन्तं तस्मिन् आश्रमे वासं कृत्वा प्रश्नानां प्रक्षणार्थं मुनिं पार्श्वे समुपस्थिता अभवन्। तत्रादौ कत्य ऋषेः प्रपौत्रः कबन्धी ऋषिः प्रश्नाः समुपस्थापितवन्तः। अत्र प्रथमे प्रश्ने प्रजोत्पत्तिः, जगतः उत्पत्तिः, सूर्यचन्द्रमा इत्युभयोः विषये, प्राणाः रयिश्चोभयो दृष्टिकथनं, परमेश्वरस्योपासनाप्रकारः, मासादौ प्रजापति इष्टिः, सत्यपालनादिश्च प्रश्नाः पृष्टाः। द्वितीये प्रश्ने भार्गवस्य त्रयः प्रश्नाः, तृतीये च प्रश्ने आश्वलायनस्य षट् प्रश्नाः सन्ति। अत्र भार्गवस्य त्रिषु प्रश्नेषु प्राणदेवस्य श्रेष्ठतानिरूपणं, परमेश्वरस्य उपासनायाः महत्त्वं, प्राणानां स्तुतिश्च विद्यते। आश्वलायनस्य षट्सु प्रश्नेषु प्राणानां शरीरे प्रवेशविधिः, प्राणस्योत्पत्तिः, प्राणापानादिवासस्थानानि, परलोकगमनं, परकायाप्रवेशः, पुनः स्पष्टीकरणं, प्राणविषयको ज्ञानस्य लौकिकपारलौकिकयोः फलानुवर्णनम्। सर्वेषां प्रश्नानाम् उत्तराणि दत्त्वा आचार्याः पिप्पलादमहोदयाः वदन्ति, य एवं विद्वान् प्राणं वेद न हास्यं प्रजाहीयते मृतो भवति तदेव श्लोकः। अर्थादनेन
प्रकारेण प्राणानां रहस्यावबोधनं कृत्वा सर्वविध संरक्षणं करोति यः तस्यावहेलनं न करोति तस्य जनस्य संतान परंपरा विनष्टं न भवति शक्ति संपन्नं भूत्वा स्वजीवनं सार्थकं करोति सः। प्रश्नोपनिषदि चतुर्थ प्रश्नतः षट् प्रश्न पर्यन्तं वर्ण्य विषयाः। चतुर्थे प्रश्ने गार्ग्य मुनिना प्रश्नाः समुत्थापिता सन्ति। तत्र गार्ग्यः पृच्छति भगवन् एतस्मिन् पुरुषे कानि स्वपन्ति कानि अस्मिन् जाग्रति कतर एष देवः स्वपनान् पश्यति कस्य एतत् सुखं भवति कस्मिन्नु सर्वे संप्रतिष्ठिता भवन्ति। अनेन प्रकारेण अस्मिन् प्रश्ने जीवात्मा परमात्मा विषयः सुसुप्तिकाले इन्द्रियाणां स्थानं मनः मनस्थितानां वर्णनं जीवात्मा द्वारा घटनानां अनुभवः जीवात्मा द्वारा निद्राजनित सुखस्य अनुभवः परमेश्वरस्य निरूपणं परम शांति कथनं च वर्णिता सन्ति। पंचमे प्रश्ने सत्यकामस्य प्रश्नाः सन्ति। तस्मिन् प्रश्ने ओंकारस्य उपासना अपर ब्रह्मस्वरूपे ओंकारस्य वर्णनं ओंकारस्य उपासकानां साधकानां कृते फलस्य कथनं एकमात्रा संयुक्त ओंकारोपासनया पृथ्वीलोके महत्ता प्राप्तेरुल्लेखः द्विमात्रा संयुक्त ओंकारोपासनया चंद्रलोके ऐश्वर्य प्राप्तेरुल्लेखः तिमात्रा संयुक्त ओंकारोपासनया परम पुरुषस्य साक्षात्कारस्य उपासनायाश्च रहस्यम् ओंकारोपासनायाः उपसंहारः वर्णिता सन्ति। षष्ठे प्रश्ने सुकेशा महोदयस्य प्रश्नाः सन्ति। अत्र षोडश कलायुक्त परमेश्वरस्य निरूपणम् अस्ति। पुरुषोत्तमस्य तत्त्वस्य अवबोधनाय सृष्टिक्रमस्य प्रलयस्य च वर्णनम् जन्ममृत्युरभावस्योल्लेखः उपदेशस्योपसंहारश्च सञ्जातः। षड्भिर्ऋषिभिः षड्भिर्ऋग्भिः कृतज्ञता प्रकाशनम् ऋषिवन्दनापूर्वकञ्च शान्तिपाठद्वारा प्रश्नोपनिषद् समाप्तिं गच्छति। अत्र षोडशकलाविषये पिप्पलादऋषेः कथनं साररूपेण इत्थम् अस्ति। अराइव रथनाभौ कला यस्मिन् प्रतिष्ठिताः तं वेद्य पुरुषं वेद यथा माओ मृत्यु परिव्यथ। अस्य शब्दार्थः इत्थम् अस्ति। रथनाभौ रथचक्रस्य नाभे आधारोपरि अराः इव यथा अराः स्थिताः भवन्ति यस्मिन् कलाः प्रसिद्धः प्रतिष्ठिताः सर्वथा स्थितं भवति तां पुरुषं वेद्यं ज्ञानयोग्यः वेदज्ञानं कुर्यात् यथा यथा वः त्वं मृत्युः मृत्युः मा परिव्यथा इति सुखेन दुःखं न स्यात्। अत्र सारांशः अस्ति यथा रथचक्रे स्थिता अराः रथस्य नाभौ प्रविशन्ति तथैव षोडश कलानाम् आधारः परं ब्रह्म परमेश्वरः अस्ति। स एव ज्ञानयोग्योऽस्ति तस्य ज्ञानं करणीयः यतो हि तस्यानन्तरं सांसारिकी पीडा न बाधते इति सम। मुण्डकोपनिषदि प्रथममुण्डकस्य वर्ण्यविषयाः। अथर्ववेदस्य
मन्त्रभागस्याभ्यान्तरे मुण्डकोपनिषद् अस्ति। अस्मिन् त्रयः मुण्डकाः सन्ति। एकैकेषु मुण्डकेषु द्वौ द्वौ खण्डौ स्तः। अत्र प्रथममुण्डकस्य वर्ण्यविषयानां निरूपणम् इत्थं प्राप्यते। प्रथममुण्डकस्य प्रथमे खण्डे प्रथमं सूत्रम् अस्ति, ॐ ब्रह्मा देवानाम् इत्याद्यथर्वणोपनिषद्। अर्थात् अथर्ववेदस्य इयम् उपनिषद्। अत्रादौ ब्रह्मविद्यापरम्पराया उल्लेखः अनेन प्रकारेण प्राप्यते। ॐ ब्रह्मा देवानां प्रथमः सम्बभूवा, विश्वस्य कर्ता, भुवनस्य गोप्ता, स ब्रह्मविद्यां सर्वविद्याप्रतिष्ठाम्। अथर्वाय ज्येष्ठपुत्राय प्राह। अर्थात् सर्वप्रथमं ब्रह्मा विश्वस्य कर्ता, भुवनस्य गोप्ता, रक्षणकर्ता चाभवत्। स सर्वासां विद्यानाम् आधाररूपेण ब्रह्मविद्या अथर्वाय ज्येष्ठपुत्राय उक्तवान्। विश्वस्य कर्ता इत्युक्ते सर्वेषां देवतानां, महर्षीणां, प्रजापतित्यादीनां च कर्ता आसन् ब्रह्मा। भुवनस्य गोप्ता इत्युक्ते जगतः निर्माणं कृत्वा अस्य जगतः रक्षणं कथं भवेत् इति उपायोऽपि कृतवान्। ब्रह्मणः सर्वप्रथमः पुत्रः महर्षि अथर्वा आसीत्। सर्वप्रथमं ब्रह्मविद्यायाः उपदेशः अथर्वार्षये कृतवान्। किमुपदेशः कृतवान् इति अग्रिमे सूत्रे प्राप्यते। तस्मै सहोवाच, द्वे विद्ये वेदितव्ये इति ह अस्म, यद्ब्रह्मविदो वदन्ति परा चैवापरा च। महर्षि शौनकस्य प्रश्ने अङ्गिरा ऋषेः कथनम् अस्ति, इयं विद्या अथर्वा ऋषिद्वारा अङ्गी ऋषिं प्रति गतवती। ततः भरद्वाजस्य पुत्रः सत्यवहस्य पार्श्वम् आगतवती। ततो परम्पराक्रमेण अङ्गिरां प्रत्यागच्छत्। अङ्गिरां प्रति प्रश्नः करोति शौनकः। तर्हि अत्र अङ्गिराशौनकयोः संवादः विद्यते। अर्थात् ब्रह्मा तः अथर्वा, तदनन्तरम् अङ्गी, ततः सत्यवहः, ततः अङ्गिरा उत्तरं ददाति, अप्रश्नं करोति शौनकं। तर्हि मुण्डकोपनिषत् आगच्छत्। अनेनैव प्रकारेण साररूपेण एवं प्राप्यते, विद्या द्विधा भवति, पराविद्या अपराविद्या च। पराविद्याविषये प्राप्यते, ऋग्वेदो यजुर्वेदः सामवेदो अथर्ववेदः शिक्षाकल्पो व्याकरणं निरुक्तं छन्दो ज्योतिषम् इति। अथ परायया तद् अक्षरम् अधिगम्यते, आभिः विद्याभिः अक्षरं नक्षरति यं तं परमेश्वरम् अधिगन्तुं तत्त्वतः ज्ञातुं शक्यते। अत्र चतुर्णां वेदानां षण्णां वेदाङ्गानां च वर्णनं प्रथममुण्डकस्य द्वितीये खण्डे अग्निहोत्रस्य दर्शपौर्णमासस्य चातुर्मासस्य आग्रहणस्य वैश्वदेवस्य च कर्मणां सम्पादनम् अधिकारीणां कृते रावश्यकम् अस्ति इति प्रतिपादितम् अस्ति। तत्र अग्निहोत्रार्थं निर्धूमे अग्नौ यस्मिन् सप्तजिह्वाः भवन्ति तस्मिन् हवनं कर्तव्यः। काली कराली च मनोजवा च सुलोहिताया च सुदुम्रवर्णा स्फुलिङ्गिनी विश्वरुचि च देवी
लेलायमाना इति सप्त जिह्वाः। अत्र जिह्वा नामानि काली, कराली, मनोजवा, सुलोहिता, धूम्रवर्णा, स्फुलिंगनी, विश्वरुचि इत्यादय सन्ति। मुण्डकोपनिषदि द्वितीय मुण्डकस्य वर्ण्य विषयाः। द्वितीये मुण्डके जगत उत्पत्ति लयश्च वर्णितम् अस्ति। निराकारस्य परमेश्वरस्य स्वरूपस्य वर्णनम्, भगवतः विराट स्वरूपस्य वर्णनम्, जगत उत्पत्ति क्रमस्य वर्णनम्, यज्ञादि साधना, पर्वतादीनाम् उत्पत्तिः, गुहाचर नामना परमेश्वरस्य स्वरूपस्य वर्णनम्, रूपकानुवर्णनेन ब्रह्मरूपी लक्षस्य वेधन प्रकारः, परम ब्रह्मणः स्थानस्य स्वरूपस्य च वर्णनम्, तस्य ज्ञानस्य महत्त्वं, परमेश्वरस्य सर्वव्यापकता सर्वप्रकाशकतां च संबंधिताः विषयाः उभयोर खंडयोः वर्णिता सन्ति। अस्मिन् मुण्डके ब्रह्मणः विश्वरूपस्य वर्णनम् इत्थं प्राप्यते। अग्निर्मूर्धा चक्षुषी चंद्रसूर्यो दिशः श्रोत्रे वाग्विवृताश्च वेदाः, वायुः प्राणो हृदयं विश्वमस्य पद्भ्यां पृथ्वी हेस सर्वभूतांतरात्मा। अग्निर्द्युलोकः असौ वावलोको गौतमाग्निः, छान्दोग्योपनिषद् इति। अत्र अग्निः द्युलोकः, अस्य मूर्धा अर्थात् शिरः अस्ति, चन्द्रसूर्यो नेत्रे स्तः, तस्य श्रोत्रे दिशा अस्ति, वाक् अस्ति वेदवाणी, वायुः प्राण अस्ति, साङ्करभाष्ये प्राप्यते हृदयम् अन्तःकरणं विश्वं समस्तं जगतः, पदभ्यामेव पृथ्वी अस्ति, अनेन प्रकारेण सर्वभूतांतरात्मा परमेश्वरस्य विराट स्वरूपम् इत्थम् अस्ति। मुण्डकोपनिषदि तृतीय मुण्डकस्य वर्ण्य विषयाः। तृतीय मुण्डकस्य प्रथमो मन्त्रः ऋग्वेदे अथर्ववेदे च प्राप्येते। मन्त्रः अस्ति द्वासुपर्णा सयुजा सखाया समानं वृक्षं परिखस्वजाते, तयोरन्यः पिप्पलं स्वादवत्यन् अनश्नन्नन्यो अभिचाकसीति। अस्य मन्त्रस्य शब्दार्थो विद्यते सयुजा सहैव वासः, सखायाः परस्परः सखा भावयुक्तः, द्वा द्वौ सुपर्णा पक्षी समानं वृक्षं परिखस्वजाते, एकस्मिन्नेव वृक्षोपर्याश्रयं नीत्वा तिष्ठन्ति। तयोः सप्तमी द्विवचनम् अन्यः अपरः पिप्पलं वृक्षरूपी सुखदुःखात्मककर्मणां फलं, स्वादुः स्वादयुक्तः अत्ति उपभोगं करोति, अपरः अन्यः अनस्नन् न भक्षितम् अभिचाकसीति केवलं दर्शनम् एव करोति। अस्य मन्त्रस्योपरि भाष्यं लिखन्ति भगवत्पादाः शंकराचार्याः। दवा द्वौ सुपर्णा सुपर्णौ शोभनपत्तनौ सुपर्णौ पक्षिसामान्याद्वा सुपर्णौ सयुजा सयुजौ सहैव सर्वदा युक्तौ सखाया सखायौ समानव्याख्यानौ समानाभिव्यक्तिकारणौ एवं भूतौ सन्तौ समान विशेषम् उपलब्ध्यधिष्ठानतया एकं वृक्षं, वृक्षमिवोच्छेदन सामान्य शरीरं वृक्षं परिखस्वजाते, परिष्वक्तमन्तौ सुपर्णाविवैकं वृक्षं फलोपभोगार्थम्। अयं मन्त्रः अतीव प्रसिद्धम् अस्ति। अस्मिन् मन्त्रे इदं शरीरम् अश्वत्थवृक्षः अस्ति, अस्योपरि
द्वौ पक्षिणौ विराजमानौ स्तः जीवात्मा परमात्मा च द्वे शाखे विद्येते शरीर रूपी वृक्षे एकस्मिन्नेव स्थले जीवात्मा परमात्मा च विराजमानौ स्तः परञ्च तस्य शरीरस्योपर्येव प्रारब्धानुसारेण प्राप्त सुखदुःखस्योपभोगः जीवात्मा आसक्तिद्वेषपूर्वकञ्च करोति परमात्मा अनासक्तिपूर्वकं केवलं दर्शनमात्रं करोति जीवात्मा वीतशोकः कथं भविष्यतीति उपायः अग्रिमे मन्त्रे प्राप्यते श्वेतशाश्वतरूपनिषद्यपि अयं मन्त्रः प्राप्यते समाने वृक्षे पुरुषो निमग्नो अनीशया शोचति मुह्यमानः जुष्टं यदा पश्यत्यन्यमीश मस्य महिमानम् इति वीतशोकः यावत् जीवात्मा परमात्मनः आश्रयं न नेष्यति तावत् सहैव वसनेऽपि सुखदुःखस्यानुभवः करिष्यति जीवात्मा परमात्मा इत्युभयोः मेलनं कथं भविष्यति इति विषये सूत्रधारस्य निरूपणं करोति षष्ठे मन्त्रे सत्यमेव जयति नानृतं सत्येन पन्था विततो देवयानः एनाक्रमन्त्य ऋषयो ह्याप्तकामा यत्र तत्सत्यस्य परमं निधानम् अनेन प्रकारेण सत्यस्याश्रयं गृहीत्वा जीवात्मा परमात्मा उभयोः मेलनेन जीवस्य कल्याणं भविष्यति द्वितीये खण्डे आत्मदर्शनस्य साधनं प्रतिपाद्यते नायम् आत्मा प्रवचनेन लभ्यो न मेधया न बहुना श्रुतेन यमेवैष वृणुते तेन लभ्यः तस्यैष आत्मा विवृणेति तनुं स्वाम् आत्मदर्शनस्य प्राप्तिः केवलं प्रवचनेन न भवति बुद्ध्या न भवति अथवा नाधिकेन श्रवणेन भवति यस्य प्राप्तेः इच्छां करोति तस्येच्छया एवं प्राप्तिर्भवितुं शक्यते नायम् आत्मा बलहीनेन लभ्यः न च प्रमादात् तपसो वाप्य लिङ्गात् एतैरुपायैर्यतते यस्तु विद्वान् तस्येष आत्मा विशते ब्रह्मधाम अनेन प्रकारेण मुण्डकोपनिषदि बहूनि प्रकरणानि सन्ति सर्वेषां विवेचनं समयाभावान् न भवितुं शक्यते माण्डुक्योपनिषदि वर्णविषयाः माण्डुक्योपनिषद् अथर्ववेदीयः ब्राह्मणभागस्यान्तर्गते प्राप्यते अस्मिन् द्वादशमन्त्राः सन्ति मन्त्रदृष्ट्या लघु वर्तते परञ्चास्याः महत्त्वं न्यूनं नास्ति अस्योपरि भगवान् गौडपादाचार्यस्य कारिका प्राप्यते माण्डुक्योपनिषदि शाङ्करभाष्यं प्राप्यते उभाभ्याम् अद्वैतसिद्धान्तरसिकजनानां कृते अत्यन्तम् उपादेयम् अस्तीयम् उपनिषद् अस्मिन् ग्रन्थे चत्वारि प्रकरणानि सन्ति येषु प्रकरणेषु क्रमशः एकोनत्रिंशत् अष्टात्रिंशत् अष्टचत्वारिंशत् शतञ्च कारिकाः प्राप्यन्ते सर्वं सम्भूय अत्र गौडपादाचार्यमहोदयस्य पञ्चदशाधिकद्विशतं कारिकाः प्राप्यन्ते प्रथमं प्रकरणस्य नाम आगम प्रकरणम् अस्ति अस्मिन् जगत उत्पत्तेः विविधप्रयोजनानां वर्णनं विद्यते माण्डुक्योपनिषदि ओङ्कारं त्रिमात्रकं विद्यते अ ऊ म इत्यक्षराणि सन्ति ओङ्कारे द्वितीयं प्रकरणं वैतथ्यप्रकरणम् अस्ति अस्मिन् सत्यासत्यनिरूपणपूर्वकं स्वपनावस्थायां का गतिर्भवतीति सर्वम् उक्तम् अस्ति अनेकाभिः युक्तिभिः स्वपनस्य मिथ्यात्वस्य सिद्धिः अस्ति अस्य प्रकरणस्य वैशिष्ट्यम्
अनेन प्रकारेण तृतीयं प्रकरणम् अस्ति अद्वैत प्रकरणम्। अस्मिन् प्रकरणे अकारपण्य निरूपणं व्यावहारिको जीवभेदः त्रिविधाधिकारिणः उपासनाविधिः अद्वैतात्मदर्शने अविरोधः सृष्टिश्रुतेः संगतिः सदवस्तोः उत्पत्तिः तत्त्वबोधः शान्तवृत्तिस्वरूपः ब्रह्मणः स्वरूपम् अस्पर्शयोग्यस्य दुर्गता मनोनिग्रहस्य विधि मनोनिग्रहे विघ्नानि परमार्थसत्यं किमस्ति इत्यादि विषयाः वर्णिताः सन्ति। चतुर्थं प्रकरणम् अस्ति अलात् शान्ति प्रकरणम्। अस्मिन् नारायण नमस्कारः अद्वैतदर्शनस्य वन्दना द्वैतवादीनां परस्परविरोधः अजातवादनिरूपणं सद असदादिवादानाम् उत्पत्तिः हेतुफलयोः अनादित्वं बाह्यार्थवादनिरूपणं विज्ञानवादस्य खण्डनं प्रपञ्चस्य असत्यत्वे हेतुः विज्ञानाभासे अलातिस्फुरणस्य दृष्टान्तः आत्मतत्त्वनिरूपणादि विषयाश्च विवेचिताः सन्ति। ओम इत्यस्य तत्त्वस्य निरूपणार्थम् आगम प्रकरणं प्राप्यते। ओम इति एतद् अक्षरम् इदं सर्वं तस्योपकारकानां भूतं भवद् भविष्यद् इति सर्वं ओंकार एव। यच्चान्यत् त्रिकालातीतं तदपि ओंकार एव। आत्मदर्शनं प्राप्यते आगम प्रकरणे। नान्तः प्रज्ञं बहिष्प्रज्ञं नोभयतः प्रज्ञं न प्रज्ञानघनं न प्रज्ञं नाप्रज्ञम्। अदृष्ट्यम् अव्यवहार्यम् अग्राह्यम् अलक्ष्यम् अचिन्त्यम् अव्यपदेशम् एकात्मप्रत्ययसारं प्रपञ्चोपशमं शान्तं शिवम् अद्वैतम्। चतुर्थं मन्यन्ते स आत्मा सविज्ञेयः। वैतथ्यप्रकरणे अज्ञाननिवृत्ति रेवात्मज्ञानम् इति लिखितम् अस्ति। यथा निश्चितायां प्रज्वां विकल्पो विनिवर्तते रज्जुरेवेति चाद्वैत तदवत आत्मविनिश्चयः। अद्वैतप्रकरणे मनोनिग्रहस्य विषये प्राप्यते। मनसो निग्रहायत्तम् अभयं सर्वयोगिनां दुःखक्षयः प्रबोधश्चाप्यक्षया शान्तिरेव च। आलात शांति प्रकरणे आत्मनः अनिर्वचनीयता प्रकटी क्रियते। यथा स्वपने द्वयाभासं चित्तं चलति माया तथा जाग्रद्वयाभासं चित्तं चलति मायया। अनेन प्रकारेण तासु त्रिषु उपनिषत्सु बहूनि ज्ञानानि प्राप्यन्ते। अथर्ववेदीय उपनिषदां ज्ञानं सर्वेषां कृते आवश्यकम् अस्ति। अनेन प्रकारेण सारांशतया अथर्ववेदीयोपनिषदिषु प्राप्तविषयानां विवेचनम् अत्र जातः। अतः सर्वेषां कृते लाभाय इदं ज्ञानं भवेत् इति उक्त्वा अहं विरमामि। धन्यवादः।